रिद्धिसिद्धिवरदायकं गणपतिं निधिपतिं सर्वजनलोकनायकं रुद्रप्रियं यज्ञकायं नमामि हे दीर्घकायकम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् एकदन्तं कृपानन्तं सर्वाङ्गसुन्दरदर्शनं वक्रतुण्डं दिव्यरुण्डम् अपूर्वमङ्गलस्पर्शनम् लम्बोदरं पीताम्बरं नमामि हे रोमहर्षणम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष प्रेममूर्ति कामपूर्तिं चराचरहृदस्पन्दनं मन्त्रमुग्धं पापदग्धम् अग्रपूज्य देववन्दनम् प्रथमेशं श्रीगणेशं नमामि हे गौरीनन्दनम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् दिव्यतेजं कविराजं योगीजनात्मकारकं शिवानन्दं पराद्वन्द्वं भावप्रदप्रेमधारकम् विघ्ननाशं दीर्घश्वासं नमामि हे गर्वमारकम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष प्रथमं मयूरेश्वरं द्वितीयं सिद्धिविनायकं ततश्च भल्लालेश्वरम् अस्ति वरदाविनायकम् पञ्चमं चिन्तामणिदेवं षष्ठं च गिरिजात्मजम् विघ्नेश्वरं महागणपतिं नमामि अष्टदेवं हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् तरुणी लभते वरं च प्रीत्यार्थी लभते प्रेमम् विद्यार्थी लभते विद्यां च मोक्ष्यार्थी लभते धामम् अर्थार्थी लभते अर्थं च कामार्थी लभते कामम् हे गजानन गिरिजानन्दन नवीनदास भजते त्वाम् पार्वतेयं महाकायं रिद्धिसिद्धिवरदायकं गणपतिं निधिपतिं सर्वजनलोकनायकं रुद्रप्रियं यज्ञकायं नमामि हे दीर्घकायकम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् एकदन्तं कृपानन्तं सर्वाङ्गसुन्दरदर्शनं वक्रतुण्डं दिव्यरुण्डम् अपूर्वमङ्गलस्पर्शनम् लम्बोदरं पीताम्बरं नमामि हे रोमहर्षणम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष प्रेममूर्ति कामपूर्तिं चराचरहृदस्पन्दनं मन्त्रमुग्धं पापदग्धम् अग्रपूज्य देववन्दनम्
प्रथमेशं श्रीगणेशं नमामि हे गौरीनन्दनम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् दिव्यतेजं कविराजं योगीजन आत्मकारकं शिवानन्दं पराद्वन्द्वं भावप्रदप्रेमधारकम् विघ्ननाशं दीर्घश्वासं नमामि हे गर्वमारकम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष भल्लालेश्वरम् अस्ति वरदा विनायकम् पञ्चमं चिन्तामणिदेवं षष्ठं च गिरिजात्मजम् विघ्नेश्वरं महागणपतिं नमामि अष्टदेवम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष लभते वरं च प्रीत्यार्थी लभते प्रेमम् विद्यार्थी लभते विद्यां च मोक्ष्यार्थी लभते धामम् अर्थार्थी लभते अर्थं च कामार्थी लभते कामम् हे गजानन गिरिजानन्दन नवीनदास भजते त्वाम् रिद्धिसिद्धिवरदायकं गणपतिं निधिपतिं सर्वजनलोकनायकम् रुद्रप्रियं यज्ञकायं नमामि हे दीर्घकायकम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष एकदन्तं कृपानन्तं सर्वाङ्गसुन्दरदर्शनं वक्रतुण्डं दिव्यरुण्डम् अपूर्वमङ्गलस्पर्शनम् लम्बोदरं पीताम्बरं नमामि हे रोमहर्षणम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष चराचरहृदस्पन्दनं मन्त्रमुग्धं पापदग्धम् अग्रपूज्य देववन्दनम् प्रथमेशं श्रीगणेशं नमामि हे गौरीनन्दनम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् दिव्यतेजं कविराजं योगीजन आत्मकारकं शिवानन्दं पराद्वन्द्वं भावप्रदप्रेमधारकम् विघ्ननाशं दीर्घश्वासं नमामि हे गर्वमारकम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष भल्लालेश्वरम् अस्ति वरदा विनायकम् पञ्चमं चिन्तामणिदेवं षष्ठं च गिरिजात्मजम् विघ्नेश्वरं महागणपतिं
नमामि अष्टदेवं हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम्। तरुणी लभते वरं च प्रीत्यार्थी लभते प्रेमम् विद्यार्थी लभते विद्यां च मोक्ष्यार्थी लभते धामम् अर्थार्थी लभते अर्थं च कामार्थी लभते कामम्। हे गजानन गिरिजानन्दन नवीनदास भजते त्वाम्। पार्वतेयं महाकायं रिद्धिसिद्धिवरदायकं गणपतिं निधिपतिं सर्वजनलोकनायकम्। रुद्रप्रियं यज्ञकायं नमामि हे दीर्घकायकम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम्। एकदन्तं कृपानन्तं सर्वाङ्गसुन्दरदर्शनम् वक्रतुण्डं दिव्यरुण्डम् अपूर्वमङ्गलस्पर्शनम्। लम्बोदरं पीताम्बरं नमामि हे रोमहर्षणम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष चराचरहृदस्पन्दनं मन्त्रमुग्धं पापदग्धम् अग्रपूज्य देववन्दनम्। प्रथमेशं श्रीगणेशं नमामि हे गौरीनन्दनम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम्। दिव्यतेजं कविराजं योगीजन आत्मकारकं शिवानन्दं पराद्वन्द्वं भावप्रदप्रेमधारकम्। विघ्ननाशं दीर्घश्वासं नमामि हे गर्वमारकम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष भल्लालेश्वरम् अस्ति वरदा विनायकम्। पञ्चमं चिन्तामणिदेवं षष्ठं च गिरिजात्मजम् विघ्नेश्वरं महागणपतिं नमामि अष्टदेवं हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष लभते वरं च प्रीत्यार्थी लभते प्रेमम् विद्यार्थी लभते विद्यां च मोक्ष्यार्थी लभते धामम् अर्थार्थी लभते अर्थं च कामार्थी लभते कामम्। हे गजानन गिरिजानन्दन नवीनदास भजते त्वाम्। पार्वतेयं महाकायं रिद्धिसिद्धिवरदायकं गणपतिं निधिपतिं सर्वजनलोकनायकम्। रुद्रप्रियं यज्ञकायं नमामि हे दीर्घकायकम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम्। एकदन्तं कृपानन्तं सर्वाङ्गसुन्दरदर्शनं वक्रतुण्डं दिव्यरुण्डम् अपूर्वमङ्गलस्पर्शनम्।
स्पर्शनम् लम्बोदरं पीताम्बरं नमामि हे रोमहर्षणम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष प्रेममूर्ति कामपूर्तिं चराचर हृदस्पन्दनं मन्त्रमुग्धं पापदग्धम् अग्रपूज्य देववन्दनम् प्रथमेशं श्रीगणेशं नमामि हे गौरीनन्दनम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष दिव्यतेजं कविराजं योगीजन आत्मकारकं शिवानन्दं पराद्वन्द्वं भावप्रदप्रेमधारकम् विघ्ननाशं दीर्घश्वासं नमामि हे गर्वमारकम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष प्रथमं मयूरेश्वरं द्वितीयं सिद्धिविनायकं ततश्च भल्लालेश्वरम् अस्ति वरदाविनायकम् पञ्चमं चिन्तामणिदेवं षष्ठं च गिरिजात्मजम् विघ्नेश्वरं महागणपतिं नमामि अष्टदेवं हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष तरुणी लभते वरं च प्रीत्यार्थी लभते प्रेमम् विद्यार्थी लभते विद्यां च मोक्ष्यार्थी लभते धामम् अर्थार्थी लभते अर्थं च कामार्थी लभते कामम् हे गजानन गिरिजानन्दन नवीनदास भजते त्वां महाकायं रिद्धिसिद्धिवरदायकं गणपतिं निधिपतिं सर्वजनलोकनायकम् रुद्रप्रियं यज्ञकायं नमामि हे दीर्घकायकम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष एकदन्तं कृपानन्तं सर्वाङ्गसुन्दरदर्शनं वक्रतुण्डं दिव्यरुण्डम् अपूर्वमङ्गलस्पर्शनम् लम्बोदरं पीताम्बरं नमामि हे रोमहर्षणम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष प्रेममूर्ति कामपूर्तिं चराचर हृदस्पन्दनं मन्त्रमुग्धं पापदग्धम् अग्रपूज्य देववन्दनम् प्रथमेशं श्रीगणेशं नमामि हे गौरीनन्दनम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष दिव्यतेजं कविराजं योगीजन आत्मकारकं शिवानन्दं पराद्वन्द्वं भावप्रदप्रेमधारकम् विघ्ननाशं दीर्घश्वासं नमामि हे गर्वमारकम् हे गजानन
गजानन गिरिजानन्दन रक्ष मां देव रक्ष प्रथमं मयूरेश्वरं द्वितीयं सिद्धिविनायकं ततश्च भल्लालेश्वरम् अस्ति वरदाविनायकम् पञ्चमं चिन्तामणिदेवं षष्ठं च गिरिजात्मजम् विघ्नेश्वरं महागणपतिं नमामि अष्टदेवं हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् तरुणी लभते वरं च प्रीत्यार्थी लभते प्रेमम् विद्यार्थी लभते विद्यां च मोक्ष्यार्थी लभते धामम् अर्थार्थी लभते अर्थम्